सुप्रभातम। नमो नमः। सुप्रभातम। शुक्लां ब्रह्मविचारसार परमां आद्यां जगद्व्यापिनीं वीणा पुस्तकधारिणीं अभयदां जाड्यान्धिकारापहां हस्ते स्फाटिकमालिकां बिभ्रतिं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। भवतां समेषाम् अस्यां कक्षायां पुनरेकवारं हार्दं स्वागतं वर्तते। मम ध्वनिः गच्छति सम्यक्तया? आम् आम् महोदय। अस्तु, तर्हि प्रारम्भं करोमि। ह्यः अस्माकं तावत् कक्षा जाता आसीत्, तत्र अस्माभिः किं किं पठितम् इति किमपि स्मर्यते वा केनापि? मानसी वदतु। चतुर्वर्ग फल प्राप्ति काव्य प्रयोजन आम् आम्। काव्यप्रयोजनमिति तत्र चर्चितम् आसीत्। तत्र उक्तम् आसीत् चतुर्वर्गफलप्राप्तिः सुखादल्पधियामपि काव्यादेव यतस्तेन तत्स्वरूपं निगद्यते इति। तदनन्तरं भामस्य उक्तिः अपि तत्र चर्चिता आसीत्। धर्मार्थकाममोक्षेषु वैचक्षण्यं कलासु च करोति कीर्तिं प्रीतिं च साधुकाव्यनिषेवनम् इति सर्वं तत्र ह्यस्तन्यां कक्षायाम् अस्माभिः पठितम्। अधुना ततो अग्रे गच्छामः। अग्रे गच्छामः चेत् तत्र अस्माभिः किमपि चर्चा विहिता आसीत् यत् परिणतबुद्धीनाम् अथ सुकुमारबुद्धीनाम् उभयेषामपि अत्र काव्यात् चतुर्वर्गफलप्राप्तिः भवितुम् अर्हति। परन्तु वेदादिशास्त्राणि ये सन्ति तान् अधीत्य केवलं परिणतबुद्धीनाम् एव, अर्थात् ये तावत् परिणतबुद्धयः जनाः सन्ति तेषामेव, अथ च तेषाम् अपि अत्यधिककाठिन्येन न तावत् सौकर्येण चतुर्वर्गफलप्राप्तिः भवितुम् अर्हति। अतः काव्यस्य अध्ययनं, काव्यस्य वा रचनम् इत्यादिकं करणीयम् इति तावत् आचार्यविश्वनाथैः प्रतिपादितम् आसीत्। ह्यस्तन्यां कक्षायां यत् पठितं तत्र किमपि कष्टम् अथवा कोऽपि प्रश्नः अस्ति चेत् पृच्छन्तु, तदनन्तरम् अग्रे गच्छामः। अस्ति वा कोऽपि प्रश्नः? नास्ति चेत् अग्रे गच्छामः। म्यूट् अस्ति वा? वदतु वदतु मानसी। परिणतबुद्धिः इत्युक्तौ किम्? परिणतबुद्धिः अर्थात् इण्टेलिजेण्ट् इति कथयितुं शक्यते आङ्ग्लभाषायां। ये तावत् अत्यधिक इण्टेलिजेण्ट् बुद्धिमन्तः सन्ति ते तावत् परिणतबुद्धयः। येषां बुद्धिः परिणता वर्तते, श्रेष्ठा वर्तते, या सत्वरम् एव शीघ्रम् एव अवगन्तुं शक्नुवन्ति ये, ते तावत् परिणतबुद्धयः, परिपक्वबुद्धयः। अवगतवती वा? आमां तत्तु अवगतं। सुकुमारमतयः यथा बालाः येषां बुद्धिः अधुना परिणताः न सन्ति, भवादृशाः ये सन्ति ये तावत् अधुना साहित्यशास्त्रम् अध्येतुम् इच्छन्ति, अथ च अत्यधिकं ज्ञानं न वर्तते, तादृशाः ये सन्ति सुकुमारमतयः बालाः, तेषां कृते तावत् एतद् वर्तते। अवगतं वा? आम् अवगतं। किम् महोदय, पृष्ठः ध्वनिः श्रूयते। ध्वनिः न श्रूयते वा? पृष्ठः एवं वा? अन्यत्र ध्वनिः अपि श्रूयते। अन्यत् ध्वनिः अपि किमपि श्रूयते वा? आम् महोदय।
कस्यापि तत्र ध्वनिवर्धकयन्त्रम् अन्म्यूट् तु नास्ति, पश्यतु तत्र अन्ये ये सन्ति ते तावत् केवलं स्वकीयं मैक् म्यूट् कृत्वा एव तिष्ठन्तु। यदा तावत् प्रश्नाः कर्तव्याः भवति तथैव तावत् स्वकीयं मैक् अन्म्यूट् कृत्वा वदन्तु, नो चेत् मध्ये कदाचित् ध्वनिः अन्येषामपि आगच्छेत्। अधुना सम्यक् आगच्छति प्रसादमहोदयाः? ध्वनि ध्वनि अपि श्रूयते, किमपि आमाम्, अस्तु। अन्येषां तु कष्टं नास्ति, अन्ये ये सन्ति तेषां कृते ध्वनिः सम्यक् गच्छन्ति, कष्टं नास्ति, गच्छति वा? श्रूयते श्रूयते। एवम् एवम् कदाचित् स्यात् कुत्रापि समस्या, अथापि आन्लैन् मध्ये तु एतादृशी समस्या आगच्छति, तदपि सोढव्या एव अस्माभिः। तर्हि अस्तु, अग्रे गच्छामः। अस्माभिः ज्ञातं यत् आचार्यैः उक्तं चतुर्वर्गफलप्राप्तिर्हि वेदशास्त्रेभ्यो निरस्तया दुःखादेव परिणतबुद्धीनामेव जायते। यथा तत्र स्वकीय टेक्स्ट मध्ये अपि भवन्तः पश्यन्ति चेत् तत्र सर्वं लिखितं वर्तते यथा पादं जातं। तर्हि ये सन्ति परिणतबुद्धयः, तेषां वेदशास्त्रेभ्यो अपि चतुर्वर्गफलप्राप्तुः भवितुम् अर्हति। परन्तु ये तावत् सुकुमारबुद्धयः सन्ति, येषां तावत् अपि परिणता बुद्धिः न वर्तते, तेषां कथं स्यात्? तेषां तु केवलं काव्यादेव भवितुम् अर्हति इति तावत् आचार्याणां तात्पर्यम्। एतत् सर्वम् अनुभूय एव आचार्यैः उच्यते यत् चतुर्वर्गफलप्राप्तिर्हि वेदादिशास्त्रेभ्यः नीरसतया दुःखादेव अर्थात् कष्टादेव, कष्टेनैव परिणतबुद्धीनामपि जनानाम्, अर्थात् ये तावत् अत्यधिक बुद्धिमन्तः जनाः सन्ति तेषाम् अपि कदाचित् यदि वेदादिशास्त्रेभ्यः अपि चतुर्वर्गफलप्राप्तिः भवितुम् अर्हति तर्हि कष्टादेव, न तावत् सुखाद, अर्थात् अनायासेन न भवति, आयासेनैव कष्टेन भवितुम् अर्हति। अतः काव्यम् एतादृशं वर्तते यत् परमानन्दसन्दोहजनकम् अस्ति। काव्यं श्रवणादेव स्वानन्तरम् एव सद्यः तावत् ब्रह्मानन्दसहोदरः कश्चित् आनन्दः अनुभूयते। तेन काव्याध्ययनेन, काव्यस्य श्रवणेन, काव्यपठनेन परमानन्दसन्दोहजनकतया काव्यस्य सुखादेव सुकुमारबुद्धीनामपि पुनः काव्यादेव, अर्थात् काव्यादेव सुकुमारबुद्धीनां जनानां सुखपूर्वकेन तत् चतुर्वर्गफलप्राप्तुः भवितुम् अर्हति। अतः काव्ये अस्माभिः आयासः करणीयः इति तावत्। चतुर्वर्गाणां धर्मार्थकाममोक्षाणां प्राप्तिः वेदेभ्यः नाम ऋग्यजुः सामथर्वणः ये तावत् वेदाः सन्ति तेभ्यः उपनिषद्भ्यः शास्त्रेभ्यः वेदान्तन्यायादिभ्यः जायते, परन्तु कस्य जायते? केवलं परिणतबुद्धीनामेव। केवलं ये तावत् अस्माकं श्रेष्ठमतयः जनाः सन्ति, ये तावत् तादृशाः जनाः सन्ति ये वेदादिशास्त्रं पठितुं समर्थाः, तेषामेव जायते, न तु सुकुमारमतीनां। परिणतबुद्धीनामपि यदि जायते चेत् नीरसतया जायते। वेदपठनेन सरसत्वं, वेदपठनेन रसानुभूतिः भवति इति तावत् केचन एव कर्तुं, ये तावत् वेदशास्त्रज्ञाः तादृशाः सन्ति ते कर्तुं पारयन्ति, परन्तु तादृशस्य रसस्य अनुभूतिः तत्र न जायते। तेन परिणतबुद्धीनाम् अपि नीरसतया, अर्थात् आस्वादनं विनैव दुःखम् अनुभूयैव, अर्थात् कष्टादेव यदुक्तम् आचार्यैः तस्य तत्र विवरणं दीयते, दुःखम् अनुभूय एव जायते। अनन्तरं काव्यं किं भवति? तो काव्यं नाम परमानन्दसन्दोहजनकं। परमानन्दस्य यः सन्दोहः नाम प्रवाहः, परमानन्दस्य सन्दोहः अर्थात् यः प्रवाहः भवति तस्य जनकम्, अर्थात् केवल परमानन्दं सदा जनयति। तेन किं भवति? सहृदयान् आस्वादयति च काव्यं। तत्र वेदेषु इव नीरसता स्पर्श एव नास्ति। यथा वेदाः
नीरसाः इति तावत् अस्माकम् आस्तिकमतयः ये सन्ति तेषां कृते वेदस्य विषये किमपि तावत् तादृशं न वक्तव्यं, परन्तु यदि काव्यापेक्षया तुलना क्रियते चेत् काव्यं यथा सरसं भवति तथा वेदाः सरसाः न भवन्ति इति अस्माभिः ज्ञायते एव। तथैव उच्यते आचार्ये यत् वेदाः तत्र नीरसतया तत्र कदाचित् सुकुमारबुद्धीनां चतुर्वर्गफलप्राप्तिः स्यादपि, परन्तु काव्येन किं भवति, सुकुमारमतीनामपि जनानां बालानामपि चतुर्वर्गफलप्राप्तिः सुखाद् अर्थात् सुखेनैव जायते। तत् अन्यस्मात् न भवितुम् अर्हति, यतः काव्यस्य अध्ययनं करणीयम् इति तावत् आचार्याः कथयन्ति। अनन्तरं पश्यन्तु किं परिणतबुद्धयः वेदशास्त्रादिषु प्रवृत्तिं विहाय काव्ये किमर्थं प्रविशन्ति इत्यत्र मूलभागः मूले यदि पश्यन्ति भवन्तः तत्र मूले लिखितं वर्तते, प्रश्नः उत्थापयति ननु तर्हि परिणतबुद्धिभिः सत्सु वेदशास्त्रेषु किमिति काव्ये यत्नः करणीयः। अर्थात ये तावत् परिणतबुद्धयः सन्ति ते तु वेदादि शास्त्रादेव चतुर्वर्गफलप्राप्तिं कर्तुम् अर्हन्ति, तर्हि ते कथं काव्ये यत्नं कुर्वन्तु इति यदि प्रश्नः कोऽपि कथयति तर्हि तेषां कृते उत्तरं भवति कटुकौषधोपशमनीयस्य रोगस्य शीतशर्करोपशमनीयत्वे कस्य वा रोगिणः शीतशर्करा प्रवृत्तिः साधीयसी न स्यात्। एतदेव प्रश्नस्य उत्तरं तत्र प्रश्नम् उद्भाव्य पुनः उत्तरं ददाति यत् परिणतबुद्धयः ये सन्ति अर्थात् ये तावत् श्रेष्ठमतयः जनाः सन्ति ते वेदशास्त्रादिषु प्रवृत्तिं विहाय काव्ये किमर्थं प्रविशन्तु तदेव तत्र उक्तम्। तत्र मूले यदस्ति तस्यापि अत्र उल्लेखः कृतः वर्तते, ननु तर्हि परिणतबुद्धिभिः सत्सु वेदशास्त्रेषु किमिति काव्ये यत्नः करणीयः इत्यपि न वक्तव्यम् इति यदि उच्यते चेत् यद् परिणतबुद्धयः कथं वेदादिशास्त्रं विहाय काव्यं पठेयुः इति तर्हि एतत् न वक्तव्यं। कथं न वक्तव्यम् इति चेत् तत्र वदन्ति कटुकौषधोपशमनीयस्य रोगस्य रोगाः भवन्ति, भवन्तः जानन्ति रोगाः भवन्ति, यदि कस्यापि रोगः जायते चेत् तत्र उभयथा यदि शमनं कर्तुं शक्यते एतादृश औषधिः स्यात् यः तावत् कटुकः भवेत्, कटुरसयुक्तः भवेत्, अथ च कश्चित् औषधिः एतादृशः भवेत् यः तावत् किमस्ति मिष्टान्नयुक्तं तत्र भवेत्, तर्हि कस्मिन् रोगिणः तावत् रुचिः भवेयुः, रुचिः स्यात्। यदि भवतां पार्श्वे द्विप्रकारकस्य औषधेः उपस्थितिः वर्तते, एकः औषधिः वर्तते यः तिक्तः वर्तते, कटुः वर्तते, एकः औषधिः वर्तते यः तावत् मधुरः वर्तते, तर्हि तादृशः तत्र उभयोः मध्ये कस्मिन् भवतां रुचिः भवेत् तर्हि अस्माभिः सत्यमेव अस्माभिः ज्ञायते एव, वदन्तु कुत्र भवतां रुचिः भविष्यति। वै वासुदेव महाभागः वदतु, वै वासुदेव के भार्गव। अन्यः अपि कोऽपि वक्तुं पारयति यदि तत्र उभय प्रकारकस्य औषधे उपस्थितिः भवतां पार्श्वे स्यात् यद् भवन्तः तत्र अनयोः मध्ये एकं खादित्वा स्वकीयस्य रोगस्य उपशमनं कर्तुं शक्नुवन्ति, तर्हि मिष्टान्नयुक्तस्य औषधेः तत्र खादनं करिष्यति अथवा तिक्तरसयुक्तस्य औषधेः खादनं करिष्यति। मिष्टान्नयुक्तं तथैव अत्रापि अस्ति। यदि वेदादिशास्त्रिभ्यः कष्टेन तत्र चतुर्वर्गफलप्राप्तिः कर्तुं शक्यते अथ च काव्येन अनायासेन अतीव सुखेन यदि तत्र चतुर्वर्गफलप्राप्तिः भवितुम् अर्हति तर्हि अस्माभिः तर्हि कस्यापि तादृशी रुचिः न स्यात्
यद् वेदादि शास्त्रेषु एव ते प्रवर्तेरन् ते तु काव्यादिषु एव प्रवर्तनं करिष्यन्ति। तेन अनायासेन तेषां तावत् चतुर्वर्गफलप्राप्तिः भवितुम् अर्हति। तदेव शास्त्रकारस्य तावत् अत्र तात्पर्यं वर्तते यत् कटुकोषधोपशमनीयस्य रोगस्य शीतशर्करोपशमनीयत्वे कस्य वा रोगिणः शीतशर्करा प्रवृत्तिः साधीयसी न स्यात्। अस्य विवरणम् अत्र पुनः दत्तम् अस्ति। एवं विधं काव्यप्रयोजनं पुराणसम्मतम् इत्यत्र अग्निपुराणवाक्यं विष्णुपुराणवाक्यं लिखति विश्वनाथ कविराजः। अत्र काव्यस्य उपादेयत्वम् अग्निपुराणेऽपि उक्तम्। अग्निपुराणं नाम किमपि विशिष्टं पुराणं वर्तते। तत्र काव्यस्य प्रयोजनम् अपि काव्यस्य उपादेयता विषये तत्र उक्तम् अस्ति। किम् उक्तम् अस्ति? नरत्वं दुर्लभं लोके विद्या तत्र सुदुर्लभा, कवित्वं दुर्लभं तत्र शक्तिस्तत्र सुदुर्लभा। कोऽपि पठितुं शक्नोति वा? एतत् श्लोकं दृष्ट्वा पठितुं शक्नोति वा कोऽपि? नरत्वं दुर्लभं लोके विद्या तत्र सुदुर्लभा, कवित्वं दुर्लभं तत्र शक्तिस्तत्र सुदुर्लभा। सम्यक् तत्र उक्तवती। तत्र किम् उच्यते? मनुष्य जन्म यदि केनापि लभ्यते चेत् तत् दुर्लभम् एव वर्तते। कथम्? अस्माभिः ज्ञायते एव बहवः योनयः सन्ति। तेषु योनिषु भ्रमन्तः जीवः कदाचित् मनुष्य जन्म लभते। बरे भाग मानुष तन पावा इति तावत् तुलसीदासेन अपि वर्तते। तत्र यदि कदाचित् अस्माभिः मनुष्य जन्म लभ्यते अर्थात नरत्वं लभ्यते चेत् तदपि दुर्लभम् एव। तद् यदि दुर्लभं नरजन्म अस्माभिः कदाचित् प्राप्यते तदनन्तरं यदि भवान् विद्वान् भवति अथवा विदुषी भवति तत्तु तदपि तत्र सुदुर्लभा एव। अर्थात विद्या प्राप्तिः यदि भवति नरजन्मानन्तरं तदपि सुदुर्लभत्वम् एव वर्तते। अर्थात विद्या प्रापणम् अपि दुर्लभम् एव अस्ति। प्रथमं तु नरजन्म दुर्लभम्, अनन्तरं नरजन्म प्राप्तेः अनन्तरं विद्या प्राप्तिः दुर्लभा भवति। तदपि यदि कदाचित् प्राप्यते चेत् तत्र कवित्वं यदि केनापि प्राप्यते ततोपि दुर्लभं वर्तते। कवित्वं यदि प्राप्यते अर्थात नरजन्म प्राप्तिः संजाता अनन्तरं विद्या अपि प्राप्तिः संजाता। तदुभय प्राप्त्यनन्तरं यदि कवित्वं केनापि लभ्यते तत्तु नूनमेव दुर्लभं वर्तते। अतः तद् अपि अत्यधिकं प्रशंसनीयं भवति कवित्वं यदि प्राप्यते चेत्। कदाचित् कवित्वम् अपि प्राप्तं तर्हि कवित्वं यदि प्राप्तं तर्हि काव्यं करोति, परन्तु काव्यं यदि किं वदति शुभांगिनी महोदय? किमपि न। एवं वा? ध्वनिः आगच्छति। तर्हि यदि कश्चित् कविः संजातः, प्रथमं नरजन्म प्राप्तवान्, अनन्तरं सः विद्याम् अपि प्राप्तवान्, अनन्तरं कवित्वम् अपि तस्य संजातं। कवित्वं प्राप्तं काव्यं करोति, परन्तु काव्यकरणस्य शक्तिः यदि वर्तते, यथा काव्यप्रकाशेन तत्र काव्यप्रकाशकारेण तत्र शक्तिः वर्णनं वर्तते, यत् काव्यकरणाय शक्तिः यदि न लभ्यते चेत् तत्र काव्यस्य तादृशं प्राशस्त्यं न भवति, काव्यं तादृशं प्रसिद्धं न भवति, यादृशी प्रसिद्धिः अपेक्षिता वर्तते। अतः काव्यकरणशक्तिः अपि यदि तत्र प्राप्यते कदाचित् तर्हि तत्तु सुदुर्लभ एव। अर्थात तादृशी शक्तिः तु सुदुर्लभा एव वर्तते। अतः कविः यः भवति, शक्तिसम्पन्नः यः कविः भवति, सः नरयोनिषु अत्यधिकः सुदुर्लभः एव। यथा कालिदासादयः, कालिदासादीनां काव्येषु यादृशं तावत् यादृशः आनन्दः लभ्यते, तादृशः आनन्दः सामान्यकवेः काव्येषु न लभ्यते। तथैव उच्यते यत् शक्तिस्तत्र
सुदुर्लभा तेन शक्तिः आवश्यकी भवति। शक्तिं विना काव्यं न कर्तुं शक्यते। अतः अग्निपुराणे इदं तावत् पद्यमुक्तं नरत्वं दुर्लभं लोके शक्तिस्त विद्या तत्र सुदुर्लभा कवित्वं दुर्लभं लोके तत्र शक्तिस्तत्र सुदुर्लभा। अनन्तरं अग्निपुराणे अपि उक्तं त्रिवर्गसाधनं नाटकम् अर्थात् त्रिवर्गस्य तावत् साधनं भवति नाटकं। नाटकं नाम अत्र काव्यस्यापि कदाचित् उपलक्षणं भवति, आनन्दसाधनं भवति। त्रिवर्गस्य प्राप्तिः अर्थात् धर्मार्थकाम मोक्षेषु तत्र धर्म अर्थ काम इत्यस्य प्राप्तिः नाटकेन तत्र भवितुम् अर्हति इति तावत् त्रिवर्गसाधनं नाटकम् इति तावत् वर्तते। तत्र नाटकं किं भवति? तौर्यत्रिकं नृत्यगीतवाद्यं नाट्यम् इति स्मृतम् इति तावत् तत्र नाट्यस्य लक्षणम् उक्तं वर्तते। तद् नाट्यं तु वर्तते एव, तदनन्तरं ये तावत् काव्यादि अपि अस्ति तस्यापि अत्र तावत् उपलक्षणं भवति। उपलक्षणं नाम यथा भवति तद्बोधकत्वे सति तदितरबोधकत्वं। यथा कथयति यत् काकेभ्यः दधि रक्षतां, यदि कुत्रापि दधि स्थापितं गृहे कोऽपि भवतीनां वा गृहे कोऽपि यदि दधि कुत्रापि स्थापयति और भवन्तं कथयति भोः अत्र काकेभ्यो दधि रक्षतां, तर्हि भवन्तः तत्र तिष्ठन्ति, काकाः यदि आगच्छन्ति तान् वारयन्ति। परन्तु यदि काकाः नागच्छन्ति, काकः नागच्छति, कश्चित् बिडालः आगच्छति, तर्हि बिडालं प्रति किं वारणं न करोति, बिडालमपि वारयति, बिडालमपि ततः तत्र पलायनं कारयति। कथमिति चेत् बिडालः अपि दधि खादितुं शक्नोति, यथा काकः दधि खादितुं शक्नोति तथैव बिडालः अपि खादितुं शक्नोति। तो मात्रा यदि उक्तं काकेभ्यः दधि रक्षतां, तर्हि काकतः एव केवलं दध्नः रक्षा न करणीया, अपि तु दध्युपघातकाः ये सन्ति जन्तवः तेभ्यः दध्नः रक्षा करणीया। तथैव तत्र किं भवति, काकपदं दध्युपघातकानां समेषाम् उपलक्षकं भवति। तथैव अत्रापि अत्र यद् उक्तम् अस्ति किं तत्र नाट्यम् इति पदं, तद् नाट्यपदेन काव्यादीनाम् अपि उपलक्षणं वर्तते। अतः काव्यादीनाम् अपि अत्र ग्रहणं कर्तव्यं। तेन त्रिवर्गसाधनं नाट्यम् इत्यत्र नाट्यपदेन काव्यादीनाम् अपि ग्रहणं भवेत् इति तावत् तात्पर्यम् आचार्याणाम्। अवगतं वा तावता? महोदय, त्रिवर्गसाधनम् इत्युक्ते त्रिवर्गः कः? धर्मार्थकामाः, मोक्षं मोक्षं विहाय तावत् धर्मार्थकामाः। यदि चतुर्वर्गः वर्तते तर्हि धर्मार्थकाममोक्षाः, यदि त्रिवर्गः वर्तते तर्हि तद् धर्मार्थकामाः इति तावत् तात्पर्यं। धन्यवादः। एवं प्रकारेण तत्र अग्निपुराणीय वचनं तावत् भवत्कृते आचार्यैः उल्लिखितम्। अनन्तरं यदि अग्रे गच्छामः चेत् तत्र विष्णुपुराणस्य एकं पद्यं तत्र उच्यते। विष्णुपुराणस्य तत्र वचनमस्ति, काव्यालापांश्च ये केचिद् गीतकान्यखिलानि च शब्दमूर्तिधरस्येते विष्णोरंसा महात्मनः। तत्र दृश्यते स्क्रीन् मध्ये वाय वासुदेव के भार्गव इत्युभौ स्थितो वर्तेते। भवत्सु कोऽपि पठितुम् अर्हति वा? पठतु पद्यमिदं। म्यूट् अस्ति, अन्म्यूट् करोतु। स्क्रीन् मध्ये यत् पद्यं दृश्यते, काव्यालापाश्च ये केचिद् गीतकान्यखिलानि च शब्दमूर्तिधरस्येते विष्णोरंसा महात्मनः इति दृश्यते वा? आम्। तत् पठतु कोऽपि। श्रेया भवती एव पठतु, श्रेया भट्ट महाभागा। काव्यालाभेशये केचित् पठन्तु, दृश्यते वा?
स्क्रीन् मध्ये दृश्यते। हाँ भवन्तु, भवत् प्रसाद महोदय। काव्यालापेश्च ये केचित् गीतकान्यखिलानि अखिलानि च शब्दमूर्तिधरस्यैते विष्णोरंशा महात्मनः। काव्यालापाश्च आकारः तत्र वर्तते, पकारोत्तरवर्ती वर्तिनः आकार। काव्यालापांश्च तत्र काव्यालापाश्च ये केचित्, तत्र किम् उक्तं विष्णुपुराणे उक्तं, यदि यत् किमपि काव्यम् अस्माभिः पठ्यते, यत् किमपि काव्यं तत्र दृश्यते, यत् कुत्रापि तत्र गीतादिकं दृश्यते, तद् न केवलं काव्यं गीतं वा वर्तते, अपि तु महात्मनः विष्णोः अंशः एव। शब्दमूर्तिधरः यद्भगवान् विष्णुः, यः भगवान् विष्णुः वर्तते, तस्यैव महात्मनः विष्णोः अंशरूपेण एतानि सर्वाणि सन्ति। अर्थात काव्यस्य महात्म्यं वर्तते इदं विष्णुपुराणे, यत् सर्वाणि अपि काव्यानि गीतकानि अखिलानि यानि कान्यपि सन्ति, तानि सर्वाणि अपि विष्णोः अंशत्वेन एव वर्तन्ते इति तावत् तत्र उक्तम् आसीत्। एवं प्रकारेण अस्माभिः काव्यस्य तत्र किं प्रयोजनं वर्तते तद्विषये अग्निपुराणे किमुक्तं, विष्णुपुराणे किमुक्तम् इति सर्वम् अत्र तत्र अस्माभिः ज्ञातं। तत्र पद्यमिदं काव्यालापांश्च ये केचित्, काव्यानि वर्तन्ते, ये तावत् आलापाः वर्तन्ते, ये केचित् गीतकानि सन्ति, यानि कानिचन गीतकानि सन्ति, तानि अखिलानि अपि शब्दमूर्तिधरस्य महात्मनः विष्णोः अंशाः एव वर्तन्ते। अर्थात यदि शब्दस्वरूपः यदि भगवान् विष्णुः वर्तते, तर्हि तस्य शब्दस्वरूपस्य भगवान् विष्णोः अंशत्वेन एव एतानि सर्वाणि वर्तन्ते इति तावत् अस्य पद्यस्य तात्पर्यम् अस्ति। एवं प्रकारेण एतावत् पर्यन्तम् अस्माभिः काव्यस्य प्रयोजनविषये सर्वम् अपि अधिगतं। तत्र यानि कानि अपि विवेचनानि आसन् तस्य व्याख्यानम् अस्माभिः कृतं। तत्र किमपि कष्टम् अस्ति वा? तर्हि पृच्छन्तु, नो चेत् पुनः अग्रे गच्छामः। अस्ति आचार्य। वदतु। तत्र काव्यप्रयोजनं तत्र चतुर्वर्गफल अस्ति खलु वर्गः, तत्र द्वे तु ज्ञायते, किन्तु कामः मोक्षः तत् कथं भवति काव्यत्वे? तर्हि कामः कथं भवति, मोक्षः कथं भवति? आमां तदेव। तत्र पूर्वमेव अस्माभिः तत्र पूर्वमेव पठितमासीत् न, किञ्च काव्यात् धर्मप्राप्तिर्भगवन्नारायणचरणस्तवादिना इति तु धर्मस्य प्राप्तिः भवति। तदनन्तरं धर्म अर्थप्राप्तिश्च प्रत्यक्षसिद्धैव अर्थप्राप्तिः काव्यं करोति। तदनन्तरं काव्यपाठं करोति, काव्यस्य तत्र प्रकाशनादिकं यदि प्राक्तनस्य उदाहरणं भवति चेत् धावककवेः उदाहरणम् अस्माभिः ज्ञातं। धावककविः तत्र स्वकीयं नाटकादिकं विरच्य श्रीहर्षस्य कृते दत्तवान्, तेन धनप्राप्तिः सञ्जातम्। अथवा भारवेः अपि तत्र प्रसिद्धा कथा वर्तते। भारवी नाम कश्चित् महाकविः आसीत्, यस्य तावत् किरातार्जुनीयं नाम काव्यं वर्तते। भारवी अस्ति महाकविः, तस्य तावत् किरातार्जुनीयम् इति नाम काव्यं वर्तते। सः भारवेः एकवारं गृहे आसीत्, तेषां पत्नी तत्र गृहे दारिद्र्यम् अत्यधिकं सञ्जातम् आसीत्। सा उक्तवती, भोः भवान् काव्यादिकं पद्यादिकं रचयति, गृहे तु किमपि भोजनार्थं नास्ति, भवान् प्रतिदिनं तत्र काव्यरचने व्यस्तः अस्ति, अनेन काव्येन किं भविष्यति? तर्हि तस्य तत्र भारवेः हृदये तादृशं तत्र किमपि कष्टमपि जातम्। अस्य सः उक्तवान्, अस्तु अहं पश्यामि। सः एकं पद्यं रचयित्वा तत्र राज्ञः समीपे गतवान्, राज्ञः गृहं गतवान्। तत्र राज्ञः गृहं गतवान्, तत्र किम् आसीत् यत् सः राजा बहु पूर्वमेव स्वकीयां पत्नीं तत्र स्थाप्य रण इत्यस्य कृते रणार्थम् अर्थात् युद्धार्थं कुत्रापि गतवान्, अथ च कदापि सः नागतवान् आसीत्।
परन्तु पूर्वं तत्र आसीतः तत्पद्यं राज्ञम् गतवान्, तस्मै राज्ञाय समर्पितवान्। राज्ञः स तत्पद्यं प्रथमतया दृष्टवान्, अनन्तरं च तत्पद्यं तत्र गृहे यत्र बेड्रूम् भवति, वासकक्षा भवति, शयनकक्षा, तस्य उपरि तस्य पद्यस्य स्थापनं कृतवान्। अनन्तरं सः राजा युद्धं प्रति गतवान्। यदा युद्धं प्रति गतवान् राजा, भारवेः कृते धनादिकम् अत्यधिकं धनं दत्तवान्। भारवी अपि धनं नीत्वा गृहम् आगतवान्। गृहे सर्वे तावत् प्रसन्नाः जाताः। तेन पद्येन किं जातं तर्हि सः राजा यदा युद्धं प्रति गतवान्, तस्मिन् समये तस्य पत्नी गर्भवती आसीत्। सः राजा युद्धं प्रति गतवान्, अनन्तरं सः बहुवर्षपर्यन्तं नागतवान्। अनन्तरं किं जातं, तस्य पुत्रः सञ्जातः। सः राजा नासीत् तस्मिन् समये। पुत्रस्य तत्र लालनं पालनं जातं। सः पुत्रः युवा सञ्जातः। एकवारं किं जातं, यत् सर्वे जनाः तत्र एतादृशाः सञ्जाताः यत् राजा नागतवन्तः इति। राजा तत्र युद्धे कदाचित् मृतः स्यात् अथवा किमपि जातं स्यात्, एतादृशं चिन्तनं कृत्वा सर्वे निश्चिन्ताः आसन्। 20 वर्षानन्तरं वा सः राजा आगतवान्। यदा राजा आगतवान्, सः पश्यति गृहे यत् एकः युवा तस्य शयनकक्षे शयनं करोति, तस्यैव पार्श्वे तस्याः पत्नी अपि शयनं करोति। सः राजा अत्यधिकः क्रुद्धः सञ्जातः। सः एतादृशः क्रुद्धः सञ्जातः यत् स्वकीय तत्र खड्गम् उत्थाप्य तस्य तत्र मारणं कर्तव्यम् इति तावत् उद्यतः सञ्जातः। यदा सः खड्गम् उत्थापितवान्, तदैव तस्य दृष्टिः तस्मिन् पद्ये गतवान्। तत्र पश्यति सः तत्पद्यं यत् पद्यम् आसीत्, सहसा विदधीत न क्रियां न श्रूयते इति उक्तं केनापि। न श्रूयते वा मानसी? श्रूयते किन्तु मध्ये किञ्चित् श्रूयते वॉइस् आगच्छति। अस्तु अस्तु। तर्हि स राजा तत् पद्यं दृष्टवान्। पद्ये लिखितम् आसीत्, प्रसिद्धं पद्यं वर्तते तत्र भारवेः। सहसा विदधीत न क्रियाम् अविवेकः परमापदां पदं वृणुते हि मृत्स्यकारिणं गुणलुब्धाः स्वयमेव सम्पदः। सः तस्य अर्थमपि ज्ञातवान् यत् सहसा किमपि न कर्तव्यम्, उद्यते अर्थात् आवेशवशात् किमपि कार्यं न कर्तव्यं। कथमिति चेत् सहसा विदित न क्रियाम् अविवेकः परमापदां पदम्। यदि अविवेकेन किमपि कार्यं क्रियते तर्हि तत्र बह्व्यः आपदाः आगच्छन्ति। अतः तादृशम् आपदं तत्र परिहर्तुं सहसा किमपि न कर्तव्यम्। यः विमृश्य कार्यं करोति, विचारं कृत्वा कार्यं करोति, तस्य कृते गुणयुक्ता लक्ष्मी स्वयमेव आगच्छति इति तावत् तस्य चिन्तनं जातं। सः चिन्तितवान्, पस्तु मारणं तु करिष्यामि एव, अस्य पत्न्याः हननं तु करिष्यामि एव, परन्तु प्रथमतया पृच्छामि एनां यत् कथम् एतादृशी कृतवती, यद् मम गमनानन्तरम् अहं नागतवान् 20 वर्षपर्यन्तं, तर्हि कथं सा उद्वाहं कृतवती अथवा किमपि तत्र एतादृशं भवति यत् अन्येन पुरुषेण सह वर्तते, सा वर्तते इति कृत्वा सः ताम् उत्थापितवान्, अर्थात् पत्नीम् उत्थापितवान्। अनन्तरं च पृष्टवान्, भोः एषः कः? तर्हि तस्या पत्नी तम उत्थापयति, पुत्रम् उत्थापयति, अथ च कथयति, भोः बालक एष तव पिता, एषः तव पिता, एनं प्रणमतु इति। यदा पत्न्याः वचनम् एतादृशं राजा श्रुतवान्, सः अत्यधिकः प्रसन्नः जातः, अयं मम पुत्रः इति कृत्वा तस्य पुत्रस्य आलिङ्गनं कृतवान्। तेन किं जातं, तस्य पद्यस्य एव एतादृशं सामर्थ्यम् आसीत् यत् सः राजा तादृशं चिन्तनं कृतवान्, अथ च स्वकीयायाः पत्न्याः हननं न कृतवान्। अथ तेन पद्येन पूर्वमेव भारवीः अत्यधिकं धनमपि प्राप्तवान् आसीत्। अतः धनस्य प्राप्तिः तु प्रसिद्धैव, अनन्तरं कामप्राप्तिश्च अर्थद्वारेण। यदि धनं लभ्यते चेत् धनेनैव स्वकीयायाः इच्छायाः पूर्तिः भवितुम् अर्हति। अतः काव्येन धनं लभ्यते,
धनेन तावत् कामस्य प्राप्तिः भवति। कामस्य यदि प्राप्तिः भवति तर्हि कामप्राप्तिः भवति, तदनन्तरं मोक्षस्य प्राप्तिः कथं भवेत्? तर्हि उच्यते मोक्षप्राप्तिश्च एतज्जन्य धर्मफलाननुसन्धानात्। धर्म अर्थ काम इति तावत् लौकिकाः विषयाः भवति। यद् अर्थकाम तु लौकिकाः विषयाः भवति, परन्तु मोक्षः पारलौकिकः विषयः वर्तते। धर्मेण अर्थः प्राप्यते, धर्मेण यः अर्थः प्राप्यते तेन कामपूर्तिः भवति। यदि अस्माभिः धर्मस्य केवलम् आचरणं क्रियते अथ च तस्य फलः यः अर्थः कामः वर्तते तद्विषये अस्माकम् इहा नास्ति चेत् तेन धर्मेणैव मोक्षस्यापि प्राप्तिः भवति। ज्ञायते वा? धर्मेणैव मोक्षस्य प्राप्तिः संजायते। यदि धर्मेण अस्माभिः अर्थः कामः वा प्राप्तुम् इहा वर्तते तर्हि अर्थस्य कामस्य वा प्राप्तिः भवति। यदि अर्थे कामे अस्माकम् इहा न भवेत्, केवल धर्माचरणे एव इहा भवेत्, तर्हि तेन धर्माचरणेन मोक्षस्य प्राप्तिः भवति। अथवा मोक्षोपयोगी आगे वाक्ये व्युत्पत्त्याधायकत्वाच्च इति द्वितीयः अपि हेतुः तत्र दत्तः वर्तते। मोक्षोपयोगी वाक्यं यद् वर्तते वेदादिशास्त्रम् उपनिषदादि वाक्यं तस्तेषु तत्र वाक्येषु यदि अस्माकं व्युत्पत्तिः भवति, अस्माकं परिज्ञानं भवति चेत् तेनापि मोक्ष प्राप्तुं शक्यते। अतः काव्येन तदपि काव्यम् एव वर्तते। वेदाः अपि काव्यानि एव। तत्र देवस्य पश्य काव्यं न ममार न जीर्यते इति तावत् उक्तं वर्तते। देवानामेव काव्यं वर्तते न वेदाः। अतः वेदाः अपि काव्यत्वेन अस्माभिः गृह्यन्ते। तेन वेदादिषु अर्थात् उपनिषत्सु वा अस्माकं यदि मतिः गच्छति तेषां वाक्यानां यदि तत्र अस्माभिः चिन्तनं क्रियते, पठनं क्रियते, तत्र व्युत्पत्तिः आगच्छति चेत् तेनापि मोक्षस्य प्राप्तिः भवितुम् अर्हति इति तावत् तात्पर्यं। तेन काव्येन सर्वमपि धर्मार्थ काम मोक्षादीनां समेषामपि प्राप्तिः सुतरामेव सिद्ध्यति इति तावत् उक्तं। स्पष्टं वा? स्पष्टं स्पष्टम्। अस्तु, तर्हि एतावता अस्माभिः काव्यस्य श्रेया जी वदतु। कोऽपि नास्ति वा? आं महोदय इति वदति। भवतु। अवगतं सम्यक् अवगतं चेत् सम्यक्। तदनन्तरम् अस्माभिः तत्र काव्यस्य प्रयोजनम् उक्त्वा यस्य काव्यस्य विषये तावता अस्माभिः चिन्तनं कृतम् अस्ति तत् काव्यं किं भवति, काव्यस्य विषये अस्माभिः चर्चा क्रियते। काव्यस्य अंगत्वेन साहित्यदर्पणस्य तावत् विवेचनं जातं। काव्यस्य फलं किं भवति तस्य विषये विवेचनं भवति। प्रथमतया वाक्यग्रहणे पदार्थज्ञानं कारणं भवति। तर्हि काव्यं किं भवति इति तावत् विशिष्टः कश्चित् प्रश्नः आगच्छति। तत् काव्यं किं तदेव तावत् विवेचयन् आचार्यः अत्र कथयति। तत् किं स्वरूपं तत् काव्यम् इत्यपेक्षायां कश्चिदाह। अनन्तरम् एते तावत् मूलग्रन्थाः सन्ति। मूलग्रन्थः वर्तते यस्य तत्र विवेचनम् अस्माभिः एतावता कृतम् अस्ति तत्सर्वं भवद्भिः पठनीयं। यत्र कुत्रापि कष्टम् आगच्छति चेत् तत्र भवन्तः पुनः प्रष्टुं शक्नुवन्ति। अधुना अस्ति यस्य काव्यस्य विषये अस्माभिः सर्वमपि तत्र विवेचनं कृतं तत् काव्यं किम् इति तावत् कश्चित् पृच्छति। यदि सः पृच्छति चेत् तस्य प्रश्नस्य उत्तरं अत्र दीयते। तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि। तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि। तद अदोषौ अत्रैव तत्र काव्य प्रयोजनम् इति तावत् संजातं। मम्मत्कृत काव्यलक्षण खण्डन विचारः इति तावत् चतुर्थः पाठः भवतां वर्तते। भवतां ई टेक्स्ट् मध्ये चतुर्थपाठत्वेन एषः आगमिष्यति यः अधुना यत् पाठयन् अस्मि अधुना। तत्र काव्यस्य प्रथमं लक्षणम् अस्ति तत्र मम्मटस्य लक्षणं प्रथमं न मम्मटस्य लक्षणम् अस्ति। तद् अदोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि। आचार्य मम्मटस्य इदं लक्षणं प्रसिद्धं वर्तते। तत्र आचार्य मम्मटेन यत् लक्षणं कृतम् अस्ति काव्यस्य
तस्य खण्डनम् अनेन क्रियते आचार्य विश्वनाथेन। तत्र तद अदोषो शब्दार्थो सगुणावलङ्कृति पुनः क्वापि इति मम्मटस्य काव्यलक्षणमस्ति। प्रथमतया तत्र जानन्तु भवन्तः काव्यस्य अस्य काव्यलक्षणस्य तात्पर्यं किम्। अत्र सन्धिविच्छेदः वर्तते तत् अदोषौ शब्दार्थौ सगुणौ पुनः अनलङ्कृति सगुणावलङ्कृति इत्यस्य सन्धिविच्छेदः वर्तते सगुणौ अनलङ्कृति। अनेन प्रकारेण अस्य तावत् तात्पर्यं भवति तत् काव्यं भवति। तत् काव्यं भवति तर्हि किं काव्यं भवति? अदोषौ शब्दार्थौ, अदोषौ नाम दोषरहितौ शब्दार्थौ, अथ च सगुणौ अर्थात गुणयुक्तौ शब्दार्थौ, अथ च अलङ्कारयुक्तौ शब्दार्थौ काव्यं भवति। कुत्रचित् यदि अलङ्काररहितौ अपि भवतः चेत् तदपि काव्यं भवति इति तावत् मम्मटस्य तात्पर्यम्। काव्यलक्षणविषये मतद्वयं वर्तते। तत्र शब्दार्थौ काव्यम् इति भामहेन प्रथमतया तत्र उक्तम्। अनन्तरं तत्र तस्यैव तावत् प्रसिद्धिः सञ्जाता। ये तावत् अनन्तरिकाः आचार्याः आसन् ते अपि तावत् शब्दार्थौ काव्यम् इत्येव तावत् सङ्गृह्य स्वकीयं लक्षणं दत्तवन्तः। मम्मटः कथयति शब्दार्थौ काव्यं, मम्मटः अपि शब्दार्थौ काव्यम् इति स्वीकरोति। तत्र विशेषणं ददाति अदोषौ शब्दार्थौ काव्यम्, अर्थात् दोषरहितौ शब्दार्थौ काव्यं भवतः। अनन्तरं गुणसहितौ गुणयुक्तौ तावत् काव्यं भवतः, शब्दार्थौ काव्यं भवतः। अनन्तरं अनलङ्कृति अर्थात् अलङ्कारः तु स्यादेव, कदाचित् यदि अलङ्काररहितः अपि भवति, अलङ्काररहितो अपि शब्दार्थो भवति तर्हि तदपि काव्यम् इति तावत् आचार्येण उक्तम्। एतदेव तात्पर्यं भवति मम्मटस्य काव्यलक्षणस्य। ज्ञातं वा? मम्मटस्य काव्यलक्षणं ज्ञातं वा भवद्भिः? अनलङ्कृति इति पदस्य अर्थः न अवगतः। कस्य? अनलङ्कृति इति। पश्यतु, अनलङ्कृति इत्यस्य तावत् भवति न अलङ्कृति। अलङ्कृतिः नाम अलङ्कारयुक्तः यदि शब्दार्थ, अलङ्कारयुक्तौ यदि शब्दार्थो भवति चेत् अलङ्कृति, यदि अलङ्काररहितो भवति चेत् अनलङ्कृति, न अलङ्कृति अनलङ्कृति। अनलङ्कृति इति तावत् कृतिः इत्यस्य द्विवचने कृति भवति, अलङ्कृतिः इत्यस्य द्विवचने अलङ्कृति भवति। शब्दार्थो इत्यस्य विशेषणं वर्तते, अतएव अलङ्कृति इति दीर्घ इकारान्तः तत्र वर्तते। न अलङ्कृति इति न समासः यदि क्रियते तर्हि अनलङ्कृति इति शब्दस्य सिद्धिः भवति। तेन अनलङ्कृति इत्यपि विशेषणं वर्तते शब्दार्थो इत्यस्यैव, अर्थात् अलङ्काररहितो अपि शब्दार्थो कुत्रचित् काव्यं भवति। अवगतं वा? अवगतम्। हाँ, तद अर्थात तद शब्दार्थो, तद शब्दार्थो यदुक्तं तत् शब्दार्थो काव्यं भवतः। तर्हि तौ शब्दार्थो काव्यं भवतः। कथं भवतः? तर्हि सगुणो यदि भवति भवतः, अथ च दोषरहितो यदि भवतः, अथ च अलङ्कृति अस्ति चेत् सम्यक्, नास्ति चेत् अनलङ्कृति अपि कुत्रचित् काव्यत्वेन भवतः इति तावत् मम्मटस्य तात्पर्यम्। काव्यलक्षणं सम्यक् यदि ज्ञायते तर्हि एव अनन्तरस्य पाठस्य तर्हि ज्ञानं भविष्यति। कथम् इति चेत् अस्यैव विवेचनम् अग्रे तत्र आचार्यैः अस्यैव खण्डनं करिष्यते। ज्ञातं वा? ज्ञातम्। अतः एतदेव अत्र उक्तम् अस्ति, एतदेव सर्वम् अत्र लिखितमस्ति। भवान् पूर्वस्मिन् भागे पाठभागे अलङ्कारशास्त्रस्वरूपं तथा अलङ्कारशास्त्रे कृतप्रयत्नानां केषाञ्चन प्रमुखानाम् आलङ्कारिकाणां परिचयं कृतवान्। तत्र केचन आचार्याः प्रमुखाः वर्तन्ते, येषु आचार्य मम्मटस्य नाम सर्वैः सादरं गृह्यते। तद्विरचितः काव्यप्रकाशः अलङ्कारशास्त्रे जिज्ञासूनाम् इच्छां परिपूरयति। आचार्यः मम्मटः प्रथमे उल्लासे मङ्गलाचरणानन्तरं काव्यं सप्रयोजनम् इति समर्थयति। अथ सः सप्रयोजने तस्मिन् व्यवहारार्थं स्वरूपज्ञानम् आवश्यकं, काव्यस्य स्वरूपज्ञानम् आवश्यकम् अस्ति इति कृत्वा काव्यं लक्षयति। तददोषो शब्दार्थो सगुणावलङ्कृति पुनः क्वापि इति।
तदिति काव्यम तद पदेन तत्र तत्पदं भवति बुद्धिस्थ परामर्शकं तेन तदिति पदेन काव्यस्य तत्र ग्रहणं भवति। अतः अत्र तत् शब्दः पूर्वनिर्दिष्टं परामर्शति। पूर्वं च काव्य प्रयोजन निरूपण वेलायां काव्यं यशसे अर्थकृते व्यवहार विदेश वेतरक्षतये सद्यः परनिवृत्तये कान्त्या सम्मित तयोपदेशयुजे इत्यादि सर्वं तत्र पठितम्। काव्यं पदम् अत्र सन्निविष्टम् अस्ति, अतः काव्यस्य विवेचनं वर्तते। अत्र विशेष रूपेण तत्र विवेचनं वर्तते। अदोषौ सगुणौ पुनः क्वापि अनलङ्कृति शब्दार्थो तत् इत्यन्वयः इति अस्माभिः तावत् युक्तमेव। अस्य काव्यलक्षणस्य तत्र अन्वयः किं भवति? अदोषौ सगुणौ पुनः क्वापि अनलङ्कृति शब्दार्थो यद् भवति भवतः तत् काव्यम् इति तावत् तात्पर्यम्। शब्दश्च अर्थश्च शब्दार्थो कविना प्रयुक्तः शब्दः तथा विवक्षितः अर्थश्च कविना प्रयुक्तः शब्दः और तथा विवक्षितः अर्थश्च शब्दार्थो भवतः कवेः शब्दार्थयोः इतरैः प्रयुक्ताभ्यां शब्दार्थाभ्यां महत्त्वं दरीदृश्यते। अर्थात वयमपि शब्दार्थयोः प्रयोगं कुर्मः अथ च कविः अपि शब्दार्थयोः प्रयोगं करोति चेत् कवेः शब्दार्थयोः महात्म्यम् अधिकं भवति। तेन तत्र रसस्य अनुभूतिः जायते। अस्माकं यौ शब्दार्थो भवतः तेन तावत् तादृशी रसस्य अनुभूतिः न संजायते। अतः रसस्य तत्र कविप्रयुक्तस्य शब्दार्थयोः कविप्रयुक्तयोः शब्दार्थयोः महात्म्यम् अधिकम् अस्ति। तन्महत्त्वं विशेषणे अत्र प्रतिपाद्यते। तन्महत्त्वं कथं भवति? तर्हि तेषां यद् भवति अर्थात् कवेः यः शब्दार्थो भवतः तत्र अदोषो अर्थात् न दोषो न भवतः। दोषो नाम रसापकर्षकः भवति। रसस्य यः अपकर्षः करोति सः रसापकर्षकः। अर्थात् यदि तादृशं किमपि स्यात् चेत् तत्र काव्यश्रवणे दोषः तेन काव्यश्रवणेन तादृशः आनन्दः नागच्छति यादृशस्य आनन्दस्य अनुभूतिः अपेक्षिता वर्तते। अतः दोषः यदि भवति चेत् दोषः रसस्य अपकर्षकः भवति। सप्तमोल्लासे अत्रैव तस्यां दोषाणां वर्णनं भविष्यति। भवद्भिः अग्रे तत्र पठिष्यते। तत्र अनन्तरं किं भवति? गुणैः सह वर्तते इति सगुणौ। अर्थात् एते तत्र एतौ शब्दार्थौ सगुणौ अपि तत्र भवितव्यौ। गुणाः किं भवति? रसोत्कर्षकाः। गुणाः भवन्ति रसोत्कर्षकाः। दोषाः भवन्ति रसापकर्षकाः। अर्थात् दोषेन रसस्य अपकर्षः क्रियते। गुणेन किं भवति? दोषस्य उत्कर्षः क्रियते। अतः काव्ये यौ शब्दार्थौ भवितव्यौ तौ सगुणौ भवितव्यौ दोषरहितो भवितव्यो इति तावत् तत्र आचार्याणां तात्पर्यं भवति। गुणाः भवन्ति माधुर्यम् ओजः प्रसादः इति तावत् त्रयः मम्मटाचार्येण स्वीकृताः सन्ति। गुणानां रसधर्मत्वम् अनेन आचार्येण स्वीक्रियते। रसाश्च शब्दार्थाभ्यां प्रकाशन्ति इत्यतः परम्परया शब्दार्थधर्मतायाम् अङ्गीकृतायां न दोषो। अर्थात् गुणाः शब्दार्थधर्मरूपेण तत्र स्वीक्रियन्ते। रसावलम्बिनो भूत्वा रसम् उत्कर्षयन्ति गुणाः। अर्थात् रसस्य आलम्बनं कृत्वा रसमेव उत्कर्षयन्ति। अष्टमोल्लासे ग्रन्थकारेण सविस्तर प्रतिपादनं कृतम् अस्ति। यथा यदा भवन्तः तत्र साहित्यदर्पणस्य तत्र मम्मटाचार्यस्य तत्र अष्टमोल्लासः पठिष्यते तत्र गुणस्य विवेचनं वर्तते। माधुर्यादीनां लक्षणकरणद्वारा परम्परया शब्दार्थधर्मत्वे विशेषरूपेण रसव्यञ्जकत्वं कथं सिद्ध्यति इति संसाधयति तत्रैव उल्लासे। अर्थात् तत्रैव समेष अत्र सर्वेषां गुणानां विवेचनं कृत्वा तेषां कथं रसस्य उत्कर्षकत्वं भवति तत्सर्वं प्रतिपादितं वर्तते। माधुर्यगुणं प्रतिव्यञ्जकाः वर्णरचनाः तथा च ओजो गुणव्यञ्जकाः प्रसादगुणव्यञ्जकाश्च वर्णरचनाः कथं भवितव्याः इति तावत् सर्वम् अपि तत्र काव्यप्रकाशे वर्तते। न अलङ्कृतिः ययोः तौ अनलङ्कृतिः यथा तावत् अस्माभिः प्रतिपादितमेव। अलङ्कृतिः नाम अलङ्कारः। अनलङ्कृतिः पुनः क्वापि इत्यनेन इदं लभ्यते यत् सर्वत्र सालङ्कारौ शब्दार्थौ काव्यम् इति उक्तमेव। यत् अलङ्कारौ तावत् अलङ्कारः आवश्यकः एव काव्यस्य कृते। तेन सर्वत्र सालङ्कारौ शब्दार्थौ काव्यम्। क्वचित् तु स्फुटालङ्कारविधेऽपि तत्रापि अलङ्कारः भवति
परन्तु तस्य स्फुटता न भवति, अतः स्फुटकालङ्कारविरहत्वेऽपि तस्य काव्यस्य काव्यत्व हानिः न जायते। अलङ्काराः किं भवन्ति तर्हि अलङ्काराः अपि चमत्कारहेतवः सन्ति। चमत्कारस्य हेतुः तावत् अलङ्कारः वर्तते, अतः काव्ये अलङ्काराः अपि आवश्यकाः, किन्तु शब्दार्थनिष्ठाः भूत्वा रसादीन् उत्कर्षयन्ति। यथा गुणौ रसनिष्ठं भूत्वा तत्र रसस्य उत्कर्षणं रसम् उत्कर्षयन्ति, अलङ्कारः शब्दार्थनिष्ठाः भूत्वा रसादीन् तत्र उत्कर्षयन्ति इति तावत् आचार्याणां तात्पर्यम्। अस्मिन् विषये तत्र उक्तम् अस्ति, उपकुर्वन्ति तं सन्तं यङ्गद्वारेण जातुचित् हारादिवद् अलङ्कारास्तेनु प्राशोपमार्य। इदं तावत् अलङ्कारस्य लक्षणम् आचार्येण मम्मटेन दत्तम् अस्ति। अर्थात् अङ्गद्वारेण ये तावत् उपकुर्वन्ति रसस्य उपकारं कुर्वन्ति, तादृशाः अनुप्रासोपमादयः यथा मनुष्याणाम् अर्थात् वनितानां काचिद् अङ्गनानां यथा हारादयः अलङ्काराः भवन्ति, यथा अस्माकं तावत् गृहे नार्यः महिलाः वा बालिकाः वा तत्र हारादिकं गृह्णन्ति, तथैव शब्दार्थयोः कृते अनुप्रासोपमादयः शोभावर्धकाः भवन्ति इति तावत् तात्पर्यम् आचार्याणाम्। तत्र दोषस्य विषये अपि सामान्यतया अस्माभिः ज्ञातं यत् दोषाः रसस्य अपकर्षकाः भवन्ति। तत्र श्रुतिकटुः यदि दोषः वर्तते तर्हि काव्ये तावत् श्रुतौ कटुता आगच्छति। चित्तसंस्कृतिः दोषः भवति, तत्र किं भवति लक्षणधर्महीनः यदि किमपि काव्यं भवति तत्र चित्तसंस्कृतिः दोषः आगच्छति। अनेन प्रकारेण बहवः दोषाः सन्ति। पदगत दोषाः भवन्ति, वाक्यगत दोषाः भवन्ति, रसगत दोषाः भवन्ति। एतेषां दोषाणां विवेचनं सप्तमोल्लासे वर्तते। तेन किं भवति, तेषां दोषाणां यदि तत्र सद्भावः वर्तते चेत् काव्यं तादृशम् उत्कृष्टं न भवति। अनन्तरं रसस्य यदि तत्र उपस्थितिः वर्तते तेन काव्यस्य तावत् माहात्म्यं वर्धते, काव्यम् उत्कृष्टं भवति। अलङ्कारः अपि आवश्यकः भवति काव्यस्य कृते। अथ च कुत्रचित् यदि स्फुटालङ्कारः न वर्तते तत्रापि काव्यत्वं भवत्येव, परन्तु अलङ्कारस्य आवश्यकता तु वर्तते। स्फुटालङ्कारविरहेऽपि कुत्रचित् काव्यं स्वीकर्तुं शक्यते इति तावत् आचार्याणां तात्पर्यम्। अनेन प्रकारेण काव्यस्य मम्मटाचार्यस्य यत् काव्यलक्षणं वर्तते तदपि भवद्भिः ज्ञातम्। अनन्तरम् आचार्याः स्वकीयमूलग्रन्थे तत्र कथयति। एतत् सर्वं तत्र पठिष्यामि। अत्र कथयति एतत् चिन्त्यम्, अर्थात् विश्वनाथः कथयत् भवद्भिः यत् तावत् काव्यस्य लक्षणम् उक्तं तद् अदोषो शब्दार्थो सगुणावलङ्कृति पुनः क्वापि इति तत् चिन्त्यम् अस्ति। अर्थात् एतत् लक्षणम् उपयुक्तं लक्षणं न वर्तते इति तावत् विश्वनाथः आचार्यः कथयति। अस्माभिः तत्र पाठस्य नाम एव दृष्टमासीत् यत् मम्मटकृतकाव्यलक्षणखण्डनविचारः। तर्हि मम्मटकृतकाव्यलक्षणखण्डनविचारः अस्ति चेत् मम्मटस्य काव्यलक्षणस्य खण्डनं कर्तव्यम्। अतः आचार्यः विश्वनाथः वदति यद् भवद्भिः यद् एतत् लक्षणम् उक्तं, किं लक्षणं वदतु नाम लक्षणं किम् अस्ति काव्यस्य, किम् उक्तं लक्षणम् अधुना अस्माभिः, तद् अदोषौ शब्दार्थौ सगुणावलङ्कृति पुनः क्वापि। एतत् भवद्भिः सर्वैः स्मर्तव्यम्। एतद् लक्षणस्य यस्य लक्षणस्य स्मरणं करणीयं। वारं वारम् एतत् लक्षणम् आगमिष्यति पाठे। अतः एतत् यद् लक्षणं भवद्भिः मम्मटाचार्यैः उक्तं तद् विश्वनाथदृष्ट्या आचार्यविश्वनाथदृष्ट्या चिन्त्यम् अस्ति, दोषयुक्तं वर्तते, चिन्तनीयं वर्तते इति तावत् आचार्यः विश्वनाथः कथयति। कथम् इति चेत् यदि दोषरहितस्यैव काव्य किं वदति लक्षणस्य नाम वा आम् तद् लिखतु। यदि लिखितम् अस्ति तत्र टेक्स्ट् मध्ये तु लिखितमेव अस्ति तद् अदोषौ पदार्थौ सगुणावलङ्कृति पुनः क्वापि। तद् अदोषौ
शब्दार्थौ सगुणा वनलङ्कृति पुनः कापि इति तावत् लक्षणं वर्तते मम्मटभट्टस्य काव्यस्य विषये। काव्यलक्षणं प्रसिद्धं लक्षणम् अस्ति। यदि भवन्तः साहित्यं पठन्ति चेत् साहित्यशास्त्रे यदि एकं लक्षणं काव्यस्य प्रसिद्धं वर्तते, अत्यधिकं प्रसिद्धं, तर्हि तल्लक्षणं भवति मम्मटाचार्यस्यैव काव्यलक्षणं। तत् काव्यं लक्षणं भवति तद् अदोषौ शब्दार्थौ सगुणा वनलङ्कृति पुनः क्वापि। एतल्लक्षणं काव्यस्य प्रसिद्धं लक्षणं वर्तते। भवन्तः सर्वे रटनं कुर्वन्तु अस्य लक्षणस्य। तत्र स्मरणं यदि भवति चेत् वारं वारम् अस्य लक्षणस्य तत्र विवेचनं करिष्यते अग्रे। एतावता अस्माभिः तावत् काव्यप्रयोजनस्य ये अवशिष्टाः अंशाः आसन् तद्विषये अस्माभिः ज्ञातम्। अनन्तरं च काव्यस्य लक्षणं यद् मम्मटाचार्यस्य वर्तते तस्य विवेचनम् अपि अस्माभिः ज्ञातं। तत्र दोषः किं भवति इति विषये अपि ज्ञातं, गुणाः किं भवन्ति इति विषये अपि ज्ञातम्। अनन्तरम् अलङ्काराः किं भवन्ति इति विषये अपि ज्ञातम्। अथ च दोषाणां काव्यलक्षणे कीदृशं तावत् भवति, गुणानां तावत् काव्ये कथं तावत् उपयोगः भवति, अथ च अलङ्काराणां माहात्म्यं किं वर्तते, एतत् अपि अस्माभिः ज्ञातम्। अथ च काव्यलक्षणस्य विषये ये तावत् विवेचनं यत् विवेचनम् आवश्यकम् आसीत् तत्सर्वम् अस्माभिः कृतम्। अनन्तरं भवताम् ई टेक्स्ट् मध्ये सर्वं लिखितं वर्तते, पठन्तु। यः पाठः भवतां कृते निर्धारितः वर्तते तत्सर्वं पठन्तु। पठनेन किं भविष्यति, बहूनां विषयाणां तत्र अवगमनं भविष्यति। तत्र यदि कोऽपि प्रश्नः आगच्छति चेत् अनन्तरं पृच्छन्तु। एवं प्रकारेण अद्यतनः पाठः अस्माभिः अत्रैव मम दृष्ट्या समाप्यते। भवतां प्रश्नाः यदि सन्ति चेत् अस्माकं पार्श्वे 3 निमेषत्रयं वर्तते, तत्र प्रष्टुं शक्नुवन्ति। अद्य यः पाठः सञ्जातः तद्विषये भवतां यदि कोऽपि प्रश्नः वर्तते चेत् पृच्छन्तु। महोदय, उल्लासः इति अर्थः कः? उल्लासः नाम काव्यस्य तावत् यदि अध्याये विभाजनं यथा भवति न तथैव अध्यायस्य एव तावत् पर्यायत्वेन तत्र कथितुं शक्यते। यद् उल्लासः अर्थात् प्रथमः उल्लासः, द्वितीयः एवं क्रमेण तत्र ग्रन्थानां विभाजनं वर्तते। प्रथम परिच्छेदः, द्वितीय परिच्छेदः एवं क्रमेण अपि साहित्यदर्पणस्य ग्रन्थस्य विभाजनं तत्र विभाजनं वर्तते। तत्र काव्यप्रकाशः यः ग्रन्थः काव्यप्रकाशः यः ग्रन्थः वर्तते मम्मटस्य, तस्य विभाजनम् उल्लासेषु वर्तते। अतः प्रथमोल्लासः, द्वितीयोल्लासः, भवन्तः सप्तमे उल्लासे पठिष्यन्ति। नाम काव्यप्रकाशस्य यः सप्तमः तत्र प्रभागः वर्तते तस्य नाम सप्तमोल्लासः, तत्र विवेचनं वर्तते। अथैव प्रथमपरिच्छेदे इति साहित्यदर्पणस्य विभाजनं परिच्छेदे वर्तते। ग्रन्थविभाजनस्य तत्र नाम विशेषः भवति। कति उल्लासः? 10 उल्लासः खलु? 10 उल्लासः। अथ साहित्यदर्पणे 10 परिच्छेदाः, अथ च काव्यप्रकाशे 10 उल्लासाः। धन्यवादः। अस्तु। पूर्वी एम काकोल महोदया, पूर्वी महोदया किमपि प्रष्टुम् इच्छति वा? नास्ति महोदय। अन्यस्य कस्यापि प्रश्नः वर्तते? प्रथमपाठस्य वीडियो मया स्थापितं ह्यः, दृष्टवन्तः वा? धन्यवादः। पूर्णिमा महोदया उक्तवती। आम्, तृतीयपाठः MSP मध्ये न स्थापितवान्। तृतीयपाठः मन्ये न सञ्जातः आसीत्, विरामदिवसः आसीत् तस्मिन् दिने। प्रायः तत्र विरामदिवसे न जातः। अथ च एकस्य पाठस्य रिकार्डिङ्ग् एव न जातं, मया विस्मृतं रिकार्डिङ्ग् करणीयमिति। अतएव अद्य न रिकार्डिङ्ग् क्रियते, परन्तु तद्दिने विस्मरणं जातं। सर्वं तत्र पाठः सञ्जातः परन्तु रिकार्डिङ्ग् एव न जातः।
रिकार्डिंग न जाता चेत् न लभ्यते, अतएव तत्र न स्थापितम्। अतः पाठस्य आरम्भे भवद्भिः अपि स्मारणीयः रिकार्डिंग कुर्वन्तु इति, नो चेत् विस्मरणं भविष्यति। अत्र कक्षा रिकार्डिंग् लभ्यते वा? रिकार्डिंग वीडियो रिकार्डिंग लभ्यते? तत्र LMS मध्ये स्थाप्यते, यस्य रिकार्डिंग क्रियते यस्य पाठस्य तेषां सर्वेषां अद्यतनस्य पाठस्य रिकार्डिंग क्रियते। पाठानन्तरं सायङ्कालपर्यन्तं तत्र प्रायः गमिष्यति अथवा श्वः गमिष्यति, परन्तु गमिष्यति। अस्तु महोदय। अन्येषां कोऽपि प्रश्नः, नो चेत् अस्माकं समयः सञ्जातः, अत्रैव प्रायः विरामं लप्स्ये। तत्र भवतु नाम अद्यतनस्य पाठस्य तत्रैव विरामं कुर्मः। भवतां दिनं तेषाम् अध्ययनं सम्यक् स्यात् इत्येव कामना। शुभदिनं। नमो नमः। धन्यवादः। धन्यवादः महोदय। नमो नमः। धन्यवादः महोदय। स्वागतम्।